तटिल्लिकातन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णामाप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महन्तः पश्यन्तो ददति परमाह्लादलहरीं भवानी त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्यपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतद्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशि चूडालमकुटम्।